पञ्चविंशः सर्गः। खरसैन्यावमर्दः। अवष्टब्दधनुं रामं क्रुद्धं च रिपुघातिनं ददर्शाशममागम्य खरः सह पुरःसरैः तं दृष्ट्वा सचरं चापमुद्यम्य खरनिस्वनं रामस्याभिमुखं सूतं चोद्यतामित्यचोदयत्। स खरस्याग्न्या सूतस्तुरगान् समचोदयत्। यत्र रामो महाभावरेको धून्वन् धनुः तन्तु निष्पतितं दृष्ट्वा सर्वे ते रजनीचराः नर्दमाना महानादं सचिवाः पर्यवारयन्। स तेषां यातु धानानां मध्ये रथगतः करः बभूव मध्ये ताराणां लोहिताङ्ग इवोदितः। तातः शरसहस्रेण राममप्रतिमोजसम् अर्दयित्वा महानादं ननाद समरे खरः। ततस्तं भीमधन्वानं क्रुद्धाः सर्वे निशाचराः रामं नानाविधैः शस्त्रैरभ्यवर्षन्त दुर्जयम् मुद्गरैः पट्टिशैः शूलैः प्रासैः खड्गैः परश्वथैः। राक्षसाः समरे रामं निजघ्नो रोषतत्पराः ते बलाहकसङ्काशा महानादा महोजसः अभ्यधावन्तकाकुत्स्थं रथैर्वाजिभिरेव च गजैः पर्वतकूटाभैः रामं युद्धे जिघांसवः। ते रामे शरवर्षाणि व्यसृजन् रक्षसाङ्गणाः शैलेन्द्रमिव दाराभिर्वर्षमाणा बलाहकाः सतैः परिवृतो घोरैराघवो रक्षसाङ्गणैः स्थितिष्विव महादेवो वृतः परिषदाङ्गणैः तानि मुक्तानि शस्त्राणि यातु धानैः सराघवः प्रतिजग्राह विशिखैर्नद्योघानि वसागरः सतैः प्रहरणैर्घोरैराभिन्नगात्रो न विव्यथे रामः प्रदीप्तैर्बहुभिर्वज्रैरिव महाचलः सविद्धः क्षतजादिग्धः सर्वगात्रेषु राघवः बभूव रामः सन्ध्याभ्रैर्दिवाकर इवावृतः विषयतुर्देवगन्धर्वाः सिद्धाश्च परमर्षयः एकं सहस्रैर्बहुभिस्तदा दृष्ट्वा समावृतं ततो रामः सुसंक्रुद्धो मण्डलीकृतकार्मुकः ससर्ज निशितान् बाणान् शतशोऽथ सहस्रशः दुरापारान् दुर्विषहान् कालदण्डोपमान् रणे मुमोच लीलया रामः कङ्कपत्रान् जिह्मगान् ते शराः शत्रुसैन्येषु मुक्ता रामेण लीलया आददु रक्षसां प्राणान् पाशाः कालकृता इव भित्त्वा राक्षसदेहांस्तांस्थे शरा रुधिराप्लुताः अन्तरिक्षकतारेजुः दीप्ताग्निसमतेजसः असङ्ख्येयास्तु रामस्य सायकाश्चापमण्डलात् विनिष्पेतुरतीवोग्रा रक्षः प्राणापहारिणः धनूंषि च ध्वजाग्राणि वर्माणि च शिरांसि च बाहून् सहस्ताभरणान् ऊरून् करिकरोपमान् चिच्छेदः रामः समरे शतशोथसहस्रशः हयान् काञ्चनसन्नाहान् रथयुक्तान् ससारथीन् गजांश्च सगरोरोहान् सहजान् सादिनस्तथा चिच्चिदुर्भिबिदुश्चापि रामचापगुणाच्युताः पदातीन् समरे दृष्ट्वा ह्यनयद्यमसादनं ततो नालीकनाराचैस्तीक्ष्णाग्रैश्च विकर्णिभिः भीममार्तस्वरं चक्रुः भिद्यमाना निशाचराः तत्सैन्यं निशितैर्बाणैरर्दितं मर्मभेदिभिः रामेण च सुखं लेभे शुष्कं वनमिवाग्निना केचिद्भीमबलाः शूरा शूलान् खड्गान् परश्वथान् रामस्याभिमुखं गत्वा चिक्षिपुः परमायुधान् तानि बाणैर्महाबाहो शस्त्राण्यावार्य राघवः जहारसमरे प्राणाश्चिच्छेद च शिरोधरान् ते छिन्नशिरसः पेतुः छिन्नवर्मशरासनाः सुपर्णवातविक्षिप्ता जगत्यां पादपायथा अवशिष्टाश्च ये तत्र विषण्णाश्च निशाचराः खरमेवाभ्यधावन्त शरणार्थं शरार्दिताः तान् सर्वान् पुनरादाय समाश्वास्य च दूषणः अभ्यधावत काकुत्स्थं क्रुद्धो रुद्रमिवान्तकः विवृत्तास्तु पुनः सर्वे दूषणाश्रयनिर्भयाः राममेवाभ्यधावन्त सालतालशिलायुधाः शूलमुत्करहस्ताश्च चापहस्ता महाबलाः सृजन्तः शरवर्षाणि शस्त्रवर्षाणि संयुगे द्रुमवर्षाणि मुच्छन्तः शिलवर्षाणि राक्षसाः तद्बभूवाद्भुतं युद्धं तुमुलं रोमहर्षणं रामस्य च महाघोरं पुनस्तेषां च रक्षसा
ते समन्तादभिक्रुद्धा राघवं पुनरभ्ययुः तैश्च सर्वा दिशो दृष्ट्वा प्रदिशश्च समावृताः राक्षसैरुद्यतप्रासैः शरवर्षाभिवर्षिभिः सकृत्वा भैरवन्नादमस्त्रं परमभास्वरं संयोजयत गान्धर्वं राक्षसेषु महाबलः ततः शरसहस्राणि निर्ययुश्चापमण्डलात् सर्वा दशदिशो बाणैरावार्यन्त समागतैः नाददानं शरान् घोरान् न मुञ्चन्तं शिलीमुखान् विकर्षमाणं पश्यन्ति राक्षसास्ते शरार्दिताः शरान्धकारमाकाशमावृणोत् स दिवाकरं बभूवावस्थितो रामः प्रवमन्निव तान् शरान् युगपत्पतमानैश्च युगपच्छ हतैर्भृशं युगपत्पतितैश्चैव विकीर्णा वसुधाभवत् निहताः पतिताः क्षीणश्चिन्ना भिन्ना विदारिताः तत्र तत्र स्म दृश्यन्ते राक्षसास्ते सहस्रशः सोष्णीषैरुत्तमाङ्गैश्च साङ्गैर्बहुभिस्तथा ऊरभिर्जानुभिश्चिन्नैर्नानारूपविभूषणैः हयैश्च द्वीपमुख्यैश्च रथैर्भिन्नैरनेकशः चामरैर्व्यजनैश्छत्रैर्ध्वजैर्नानाविधैरपि रामस्य बाणाभिहतैर्विचित्रैः शूलपट्टिशैः विच्छिन्नैः समरे भीमविकीर्णाद्भूद्भयङ्करा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे खरसैन्यावमर्दो नाम पञ्चविंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।